Tathatam dharma goptaram dharmam marusha rupinam purusham shashvatam vande yuga dharma vidhayinam yuga dharma vidhayinam नमस्ते रुद्रमन्यवहुतो दैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या दैषः शिवदमा शिवं बभूवते धनुः शिवाशयव्यायातवतयानो रुद्रमृढय या ते रुद्रः शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशं तमया गिरिशं धाविचाकशीः यामिशं गिरिशं दहस्ते बिभर्ष्यस्तवे शिवां गिरिप्रदां कुरुमाभिपुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्च वदामसि यथानः सर्वमिज्जगत यक्ष्मदुं सुमना असद अध्यवोचतदि वक्ता प्रथमो दैव्योऽभिषग अहेकंश्च सर्वा आजम्भयन् सर्वा आश्चयादु धान्यः असौ यस्ताम्रो अरुण उदभद्रः सुमङ्गलः ये चेमागम् रुद्र अभितो दिक्षु श्रिदा सहस्रशो वैशागुम् हेण ईमहे असौ यो वसत्पदिनीलग्रीवो विलोहितः उतैनम् गोवा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सदृष्टो मृढयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहम् देभ्योऽकरम् नमः प्रमुञ्च धन्वदस्तमुभयोराम् नियोज्याम् याश्च देहस्तैषवः पराता भगवो वप अवदत्य धनुस्वगुम् सहस्राक्षशतेषु दे निशीर्यशल्यानाम् मुखा शिवो नः सुमनाभव विद्यन्तनुः कवर्तिनो विशल्यो पाणवागुम् उत अनेशन्यस्येषव आभुरस्य निशङ्कतिः या ते हे दर्मेणुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानाततय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेदिरस्मान्नृणक्तु विश्वतः अथो ययिषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय मृगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युम् जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः।